श्री आञ्जनेयस्तोत्रम् प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्धीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तिमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं भूरामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्गं वियद्व्याप्तकेशं भुजाश्लेषिताश्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याशु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः सुधासिन्धुमुल्लङ्घ्य नाथोऽग्निदीप्तः सुधाचौषधिस्तः प्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूष्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विशङ्को भवानेन सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्घ रमानाथ राम शमानाथ राम अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरि पीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत् प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। श्री अंगारकस्तोत्रम्। ओम अस्य श्री अंगारकस्तोत्रस्य विरूपाङ्गिरसऋषिः अग्निर्देवता गायत्री छन्दः भौमप्रीत्यर्थं जपे विनियोगः
अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युतप्रभो व्रणकरः कामदो धनहृतकुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावधोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं श्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः येऽर्चयेदग्निवामस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य गृहकृता ध्रुवम् श्रीऋणमोचकमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः करतापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौते च धरासुतं महतीं श्रियमाप्नोति यः परो धनदो युवा प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्धीति शौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तिमित्रं भजे पावनं भावना नित्यवासं भजे बालभानु प्रभाचारुभासं भजे चन्द्रिका कुन्दमन्दारहासं भजे सन्ततं भूराम भूपालदासं भजे लक्ष्मण प्राणरक्षातिदक्षं भजे तोषितानेक गीर्वाणपक्षं भजे घोर संग्राम सीमाहताक्षं भजे राम नामाति संप्राप्त रक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्गं वियद्व्याप्तकेशं भुजाश्लेषिताश्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं
कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याशु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः सुधा सिन्धुमुल्लङ्घ्यनाथोऽग्निदीप्तः सुधाचौषधिस्तः प्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूष्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विशङ्को भवानेन सीतातिशोकापहारि समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्घ रमानाथ राम शमानाथ राम अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरि पीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनुमत् प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा राम भक्ताय तुभ्यं। श्री अंगारक स्तोत्र। ओम अस्य श्री अंगारक स्तोत्रस्य विरूपांगिरस ऋषिः अग्निर्देवता गायत्री छन्दः भौम प्रीत्यर्थं जपे विनियोगः अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युतप्रभो व्रणकरः कामदोधनहृतकुजः सामगानप्रियो रक्त वस्त्रो रक्तायतेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मावधोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं श्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः येऽर्चयेदग्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च
तस्य गृहकृता ध्रुवम् श्रीऋणमोचकमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः करतापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौते च धरासुतं महतीं श्रियमाप्नोति यः परो धनदो युवा प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्धीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तिमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं भूरामभूपालदासं भजे लक्ष्मण प्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्गं वियद्व्याप्तकेशं भुजाश्लेषिताश्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याशु ते पादपद्मानुरक्तं
भक्तो नमस्ते कपिश्रेष्ठ राम प्रियो यः सुधा सिन्धुमुल्लङ्घ्य नाथोऽग्निदीप्तः सुधाचौषधिस्तः प्रगुप्त प्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूष्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विशङ्को भवानेन सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्घ रमानाथ राम शमानाथ राम अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरि पीडां शरीरे निराधारणारूढगाढ प्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनुमत् प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा राम भक्ताय तुभ्यं। श्री अंगारक स्तोत्रम्। ओम अस्य श्री अंगारक स्तोत्रस्य विरूपांगिरस ऋषिः अग्निर्देवता गायत्री छन्दः भौम प्रीत्यर्थं जपे विनियोगः अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युतप्रभो व्रणकरः कामदोधनहृतकुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावधोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं श्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः येऽर्चयेदग्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य गृहकृता ध्रुवम्। श्रीऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः करतापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्
स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौते च धरासुतं महतीं श्रियमाप्नोति यः परो धनदो युवा प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्धीति शौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तिमित्रं भजे पावनं भावना नित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं भूरामभूपालदासं भजे लक्ष्मण प्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्व्याप्तकेशं भुजाश्लेषिताश्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याशु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः सुधा सिन्धुमुल्लङ्घ्यनाथोऽग्निदीप्तः सुधा चौषधिस्तः प्रगुप्त प्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूष्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विशङ्को भवानेन सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्घ रमानाथ राम शमानाथ राम अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरि पीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनुमत् प्रभो मे दयालो
महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा राम भक्ताय तुभ्यं। श्री अंगारक स्तोत्रम्। ओम अस्य श्री अंगारक स्तोत्रस्य विरूपांगिरस ऋषिः अग्निर्देवता गायत्री छन्दः भौम प्रीत्यर्थं जपे विनियोगः अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युतप्रभो व्रणकरः कामदोधनहृतकुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावधोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं श्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः येऽर्चयेदग्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य गृहकृता ध्रुवम्। श्रीऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः करतापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौते च धरासुतं महतीं श्रियमाप्नोति यः परो धनदो युवा।
प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्धीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तिमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं भूरामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्गं वियद्व्याप्तकेशं भुजाश्लेषिताश्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याशु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः सुधा सिन्धुमुल्लङ्घ्यनाथोऽग्निदीप्तः सुधाचौषधिस्तः प्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूष्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विशङ्को भवानेन सीतातिशोकापहारि समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्घ रमानाथ राम शमानाथ राम अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरि पीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत् प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा राम भक्ताय तुभ्यं। श्री अंगारक स्तोत्र। ओम अस्य श्री अंगारक स्तोत्रस्य विरूपांगिरस ऋषिः अग्निर्देवता गायत्री छन्दः भौमप्रीत्यर्थं जपे विनियोगः अंगारकः शक्तिधरो
लोहिताङ्गोधरासुतः कुमारो मङ्गलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युतप्रभो व्रणकरः कामदोधनहृतकुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावधोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं श्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः येऽर्चयेदग्निवामस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य गृहकृता ध्रुवम् श्रीऋणमोचकमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः करतापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौते च धरासुतं महतीं श्रियमाप्नोति यः परो धनदो युवा प्रपन्नानुरागं प्रभाकाञ्चनाभं जगद्धीति शौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तिमित्रं भजे पावनं भावनानित्यवासं भजे बालभानो प्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं भूराम भूपालदासं भजे लक्ष्मण प्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्व्याप्तकेशं भुजाश्लेषिताश्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं
महासिंहनादाद्विशीर्ण त्रैलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोलिधारं कनद्यन्तनिर्धूतकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्याशु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियो यः सुधा सिन्धुमुल्लङ्घ्यनाथोऽग्निदीप्तः सुधाचौषधिस्तः प्रगुप्तप्रभावं क्षणद्रोणशैलस्य सारेण सेतुं विना भूष्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विशङ्को भवानेन सीतातिशोकापहारि समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्योरुजङ्घस्तुतामर्त्यसङ्घ रमानाथ राम शमानाथ राम अशोकेन शोकं विहाय प्रहर्षं वनान्तरघनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमत्वमेव जराभारतो भूरि पीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत् प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा राम भक्ताय तुभ्यं। श्री अंगारक स्तोत्रम्। ओम अस्य श्री अंगारक स्तोत्रस्य विरूपाङ्गिरस ऋषिः अग्निर्देवता गायत्री छन्दः भौमप्रीत्यर्थं जपे विनियोगः अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युतप्रभो व्रणकरः कामदोधनहृतकुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावधोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं श्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः येर्चयेदग्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य गृहकृता ध्रुवम्। श्रीऋणमोचकमङ्गलस्तोत्रम्।
मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः करतापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौते च धरासुतं महतीं श्रियमाप्नोति यः परो धनदो युवा।